ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः ओम्। धन्यवादः भगिनि। सो भगिनि किमपि संशयः अस्ति वा? गतसप्ताहे सूत्रद्वयं पाठितवती, भवती दृष्टवती वा? आं भगिनि, just before this class I kind of went through. I think I understood, but then abhyasah आवश्यकम् इति अहं मन्ये. आं सत्यम्. ओके, अद्य नूतनसूत्रं पठिष्यामः. एकनिमिषम्. दृश्यते वा? न त्वं सेकेण्ड्. आम्, अस्तु. सो अद्य वयं सकण्डपदे विषये पठिष्यामः. अखण्डपदम् इत्युक्ते असमस्तपदम्, एकमेव पदम् इति अर्थः. प्रथमसूत्रं द्वितीयसूत्रं तस्मिन् विषये एव अस्ति. तदनन्तरं वयं सर्वे किं पठितवन्तः? समासस्य विषये एव सूत्रं पठितवन्तः. गतसप्ताहे अपि वयं एकं सूत्रं पठितवन्तः. तत् सूत्रमपि समासस्य विषये एव. अद्य सकण्डपदम् इत्युक्ते वयं किं चिन्तयामः? केवलं समस्तपदम् इति, तादृशं न. तत्र संयुक्तपदम् इति अपि अस्ति. अतः सकण्डपदम् इत्युक्ते समस्तपदमपि तत्र अस्ति, संयुक्तपदमपि अस्ति, केवलं समस्तपदम् इति न. संयुक्तपदं प्रथमम् आदौ समस्तपदम् इत्युक्ते वयं सर्वे जानीमः, सुबन्तेषु एव समस्तपदं भवति इति. अत्र प्र इति उपसर्गः, तदपि समस्तपद सुबन्तं. नयनं कृदन्तं, तदपि सुबन्तम् एव. अतः अत्र यदा समासे पूर्वपदे निमित्तवर्णः अस्ति वा इति अस्माभिः द्रष्टव्यं. तदनन्तरम् उत्तरपदे नत्वस्य कार्यं भवति. तादृशमेव अत्रापि प्र इति उपसर्गः पूर्वपदं, तत्र निमित्तवर्णः रेपः अस्ति. नयनम् इति उत्तरपदं, तत्र नत्वस्य कार्यं भवति. अतः नयनं न मूर्धन्यनकारः भवति, नयनम् इति, प्रणयनम्. संयुक्तपदं तत्र समासः नास्ति. किमर्थं चेत् सुबन्तं योगः तिङन्तं, तत्र केवलं संयोजनं भवति, अत्र समासः नास्ति. उदाहरणं, प्र इति उपसर्गः अस्ति, निमित्तवर्णः अस्ति. तत्र क्रियापदे अत्र लट् लकारम् अहं स्वीकृतवती. किमपि लकारम् द्वितीयपदे अस्ति चेत् तत्र केवलं संयोजनमेव भवति इति अर्थः. अतः सुबन्तेषु एव समासः भवति, किन्तु सुबन्तं योगः तिङन्तं तत्र केवलं संयोजनं भवति. अतः संयुक्तपदम् इति उच्यते. अत्र प्र इति उपसर्गः अस्ति, तत्र निमित्तवर्णः अस्ति वा? अस्ति. तदनन्तरं नमति इति लट्लकाररूपं, नम् धातुः, तस्य लट्लकाररूपं नमति, तत्रापि नत्वं भवति. अतः समस्तपदं वा संयुक्तपदं वा तत्र द्वयोः विषये अपि किमपि भेदः नास्ति. अत्र नत्वं भवति एव. कः भेदः इत्युक्ते तत्र सुबन्तेषु भवति समस्तपदे, संयुक्तपदे सुबन्तं योगः तिङन्तम्, अत्र केवलं संयोजनं भवति, समासः नास्ति इति अर्थः. अतः समासे इत्युक्ते समस्तपदं,
असमासे इत्युक्ते संयुक्तपदम्। संयुक्तपदे केवलं पदस्य संयोजनं भवति, न तु समासः। अत्र उपसर्गे निमित्तं भवति, क्रियापदे नत्वस्य कार्यं भवति। संयुक्तपदे वयं पूर्वपदम् उत्तरपदम् इति न वदामः, समासे एव तादृशं वक्तुं शक्नुमः। अतः उपसर्गः इति वक्तव्यं, तत्र क्रियापदम् इति वक्तव्यम्। समासः सुबन्तानां भवति, न तु तिङन्तानाम्। अत्र किञ्चित् उदाहरणम् अपि पश्यामः, तस्मिन् समये स्पष्टं भवति। अत्र प्रणमति, अतः धातुभ्यः विद्यमानाः प्रत्ययाः द्विविधाः सन्ति। प्रणमति तत्र तिङ् प्रत्ययः अस्ति, किन्तु तत्र कृत् प्रत्ययः अस्ति, कृदन्तं, तिङन्तं कृदन्तं। तिङन्तं इत्युक्ते तत्र समासः नास्ति, कृदन्तम् इत्युक्ते तत्र समासः अस्ति। अत्र असमासे पुनः प्रणमति एव स्वीकुर्मः, प्राणायामम् एव स्वीकुर्मः। कथं भवति इति जानन्तु, किन्तु अस्माभिः अवधेयं केवलम् उपसर्गविषये, धातुः विषये एव दातव्यम्। अतः तत्र कथं प्रणमति इति भवति इत्युक्ते उपसर्गः प्र, धातुः नम्, शप् इति विकरणप्रत्ययः। अत्र शप् तत्र इष् आ इप् इति अस्ति, इष् अपि गच्छति, इप् अपि गच्छति, केवलम् अकारः अवशिष्यते। अतः विकरणप्रत्ययः अ, तिङ् प्रत्ययः ति। पठति पट् धातुः, अकारः विकरणप्रत्ययः, ति तिङ् प्रत्ययः। खादति खाद् धातुः, अकारः विकरणप्रत्ययः, ति तिङ् प्रत्ययः। तादृशम् एव अत्र किं भवति, उपसर्गः धातुः, एकनिमिषम्, धातुः कृत् प्रत्ययः सुप्रत्ययः। किन्तु अत्र एकः विषयः अस्ति, धातुः योगः तिङ् प्रत्ययः अत्र क्रियापदं भवति, किन्तु धातुः योगः कृत् प्रत्ययः योजयित्वा तत्र प्रातिपदिकम् एव भवति। अतः नी धातुः कृत् प्रत्यय योजयित्वा किं भवति, कृत् प्रत्ययः अन इति अस्ति। कृत् प्रत्यये बहवः सन्ति, तवतु अस्ति, त्वा, तुमुन्, स, तदनन्तरं ल्युट् प्रत्ययः अस्ति, नुल् अस्ति। केवलं ल्युट् प्रत्ययः स्वीकृतवती, ल्युट् प्रत्ययः अन इति भवति। तदनन्तरं सुप्रत्यय अं योजयित्वा तत्र प्रयोगः नयन इति भवति। अतः नी अन योजयित्वा नयन इति प्रातिपदिकम्, तदनन्तरं सुप्रत्यय योजयित्वा एव सुबन्तं भवति। अतः प्रनयनम् इति भवति, प्रणयनम्। सुबन्तम् अस्ति उपसर्गः, अत्र नमति इति पदं तिङन्तं भवति, तादृशम् अत्र उपसर्गः सुबन्तं भवति, नयनम् इति पदं सुबन्तं भवति। अतः संयुक्तपदम् अत्र समस्तपदं, द्वयोः अपि सकण्डं पदम् इति उच्यते। अतः सकण्डं पदम् इत्युक्ते अस्माभिः स्मर्तव्यं, तत्र संयुक्तपदमपि अस्ति, समस्तपदमपि अस्ति। भेदः केवलम् अन्तिमविषये एव अस्ति। सुबन्तम् उपसर्गः असमासे अपि अस्ति, समासे अपि अस्ति, किन्तु द्वितीयविषयः एव संयुक्तपदे तिङन्तम् इति अस्ति, समस्तपदे सुबन्तम् इति अस्ति। एकनिमिषम्। नमस्ते गोमती भगिनी, क्षम्यताम्, इदानीमेव अहं दृष्टवती। नमस्ते महोदय। स्पष्टं वा? अत्र उपसर्गः धातुः एव अस्माभिः अवधेयं दातव्यम्। अन्यविषयः जानन्तु, तत्पर्याप्तं, किन्तु उपसर्गः धातुः एव मुख्यविषयः। वयं सूत्रं दृष्ट्वा ज्ञातुं शक्नुमः कथम् उपसर्गः धातुः एव मुख्यविषयः इति।
अत्र सूत्रमस्ति उपसर्गादसमासेऽपि नोपदेशस्य इति। तस्य सूत्रस्य अर्थः वयं पृथक् पृथक् कृत्वा पश्यामः। इदानीं वयं जानीमः समासः इत्युक्ते किम्, असमासः इत्युक्ते किम्। सकण्डपदे समासः इत्युक्ते किं भवति, असमासः इत्युक्ते किम् इति वयं ज्ञातवन्तः। उपसर्गः अपि वयं जानीमः एव, उपसर्गे एव निमित्तवर्णः भवति। समासे सर्वदा पूर्वपदे, अत्र पूर्वपदम् इत्युक्ते उपसर्गः अस्ति, समासे उपसर्गे निमित्तवर्णः अस्ति वा इति द्रष्टव्यं। तदनन्तरं धातुविषये उपसर्गः योगः धातुः, धातुविषये एव नत्वं भवति, धातौ एव नत्वं भवति, तत्रैव नकारः आगच्छति। अतः नकारः कुत्र धातौ आगच्छति चेत् नत्वं भवति इति अस्माभिः वयं पठिष्यामः। उपसर्गः इति विषये वयं पश्यामः इदानीम्। अत्र वयं सर्वे जानीमः 22 उपसर्गाः सन्ति इति। किन्तु निमित्तवर्णः, अत्र रेपः, शकारः, ऋकारः, ऋकारः, एतेषु केवलं रेपः एव अस्ति। कुत्र अस्ति? 5 उपसर्गेषु सन्ति। प्र, तत्र रेपः अस्ति, परा, निर्, दुर्, क्षम्यताम्, तदनन्तरं परि। अतः 22 उपसर्गाः सन्ति, किन्तु निमित्तवर्णः केवलं 5 उपसर्गेषु एव सन्ति। निमित्तवर्णः अपि केवलम् एकः निमित्तवर्णः एव अस्ति, रेपः एव अस्ति। अतः पूर्वम् अहम् उक्तवती उपसर्गः योगः धातुः इति। अतः उपसर्गस्य स्थाने एतेषु उपसर्गेषु किमपि एकः उपसर्गः आगच्छति चेतेव तत्र निमित्तवर्णः अस्ति इति कारणेन नत्वं भवति। इदानीं स्पष्टं वा? किमपि संशयः अस्ति वा एतावता? Bhagini, can you go to the previous slide? Previous slide. Natvam Vishaya, is there a difference between these two? I mean, Samyukta Padam, Samasta Padam Madhye, Natvam Bhavati. आम्, नत्वं भवति एव। अत्र किमपि भेदः नास्ति भगिनि। अत्र द्वितीयपदं तिङन्तम् इति अस्ति चेत् असमासे इति अर्थः। द्वितीयपदं सुबन्तम् इति अस्ति चेत् समासे नत्वं भवति इति अर्थः। अत्र सूत्रे अस्ति खलु, अत्र सूत्रे किम् अस्ति? उपसर्गाद् समासे असमासे अपि इति अस्ति। अतः अत्र समासे इत्युक्ते किम्, असमासः इत्युक्ते किम्, तस्मिन् विषये एव दृष्टवती। अतः समासः इत्युक्ते समस्तपदम् इति अर्थः। समासः नास्ति चेत् असमासः इत्युक्ते संयुक्तपदम् इति अर्थः। अतः उपसर्गस्य विषये वयं दृष्टवन्तः। 5 उपसर्गेषु एव निमित्तवर्णः रेपः अस्ति। अनेन सूत्रेण यस्मिन् उपसर्गे नत्वस्य निमित्तम् अस्ति अपि च धातौ औपदेशिकावस्थायां नकारः अस्ति, तत्र नत्वं भविष्यति समासे असमासे अपि। समासे असमासे वयं ज्ञातवन्तः, उपसर्गस्य विषये अपि ज्ञातवन्तः। इदानीं धातुः एव अस्ति। धातौ कुत्र नकारः अस्ति चेत्
नत्वं भवति इति पश्यामः। उपसर्गे निमित्तवर्णः धातौ नत्वस्य कार्यं भवति, किन्तु धातौ इत्युक्ते कुत्रापि नकारः अस्ति चेत् नत्वं भवति वा? न, तादृशं न। धातोः प्रारम्भे विद्यमानस्य नकारस्य एव नत्वं भवति। अत्र वयम् उदाहरणे दृष्टवन्तः, प्रयोगः नमति, नकारः प्रथमः वर्णः, अतः प्रणमति इति भवति। तादृशमेव प्रयोगः नयनं, तत्र नकारः नयनं, तत्र नकारः प्रथमः वर्णः, अतः तत्र नत्वं भवति प्रणयनम् इति। समासे किं भवति? प्रयोगः नि इति धातुः, तस्य कृदन्तं रूपं नयनम्। असमासे तादृशं नकारादे धातु नि एव स्वीकुर्मः। प्रयोगः नि, तस्य लट् लकाररूपं नयति, प्रणयति इति अस्ति। एतत् प्रथमसोपानं। धातौ प्रथमवर्णः नकारः अस्ति वा इति अस्माभिः आदौ द्रष्टव्यं। तदनन्तरं किं कर्तव्यं? कदा भवति समासे असमासे? केवलं नकारादयः धातुः अस्ति चेत् न पर्याप्तं न। तत्र उपदेशे धातूनां मूलधातवः नकारादयः सन्ति वा इत्यपि द्रष्टव्यं। मूलधातुः इत्युक्ते एकनिमिषम्, अत्र नि इति धातुः, तस्य मूलधातुः नि इति भवति। अत्र नि नकारः मूर्धन्य नकारादयः अस्ति चेदेव नत्वं भवति। अतः धातुः केवलं दन्तव्य नकारः अस्ति वा इति द्रष्टव्यं, मूलधातुः मूर्धन्य नकारादयः वा इति द्रष्टव्यं। सोपानं द्वयमस्ति, तदा एव नत्वं भवति। केवलं प्रयोगः नि, तत्र मूर्धन्य नकारः नास्ति, किन्तु दन्तव्य नकारः अस्ति, अतः नत्वं भवति इति न। मूलधातुः किं? तत्र किम् अस्ति? मूर्धन्यधातुः, मूलधातुः मूर्धन्य नकारः अस्ति वा इति द्रष्टव्यं। तदनन्तरमेव नकारादयः अस्ति चेदेव नत्वं भवति। एकनिमिषम् अहं दर्शयामि। अत्र अष्टाध्यायी तत्र गत्वा पश्यामः चेत् धातुपाठ गत्वा तत्र नम् इति धातु एव स्वीकुर्मः। तत्र पश्यतु किम् अस्ति? नाम प्रहत्वे इति अस्ति। अत्र नम इति मूलधातुः एतत् एव, तत्र प्रथमः वर्णः मूर्धन्य नकारः अस्ति, अतः नत्वं भवति। तादृशं नि इति धातुः अस्ति चेत् तत्रापि पश्यामः किम् अस्ति इति। नि प्रापणे इति अस्ति, तत्र मूलधातुः नि प्रापणे, नि धातुः, तस्य मूलधातुः किं? नि प्रापणे, तत्र मूर्धन्य नकारः अस्ति, अतः नत्वं भवति। मूलधातुः मूर्धन्य नकारादयः अस्ति चेदेव नत्वं भवति। केवलं धातुः दन्तव्य नकारः अस्ति चेत् नत्वं न भवति। एकनिमिषम्। अत्र नि इति धातु, तस्य मूलधातुः नि, नम्, नङ्। एतादृशं मूलधातुः अपि मूर्धन्य नकारादयः अस्ति चेदेव नत्वं भवति। तत्र 35 नकारादि धातवः सन्ति। उपदेशे इत्युक्ते अष्टाध्याय्यां मूलधातुः मूर्धन्य नकारादयः अस्ति वा इति द्रष्टव्यं। तत्र 35 अस्ति तादृशं नकारादि धातवः। सर्वेषु पश्यतु किम् अस्ति? सर्वे अपि मूलधातवः मूर्धन्य नकारादयः एव अस्ति, अतः नत्वं भवति। एतेषु सर्वेषु धातुषु नत्वं
भवति। 35 धातवः सन्ति। ये सर्वेषु मूलधातुः किम् इति पश्यतु। तत्र मूर्धन्यनकारः अस्ति। अतः सर्वेषु धातुषु नत्वं भवति। कथं वयं ज्ञातुं शक्नुमः मूर्धन्यनकारादयः कस्मिन् धातौ अस्ति इति? तत्र धातुपाठः इति अस्ति, नुदन्तु। तदनन्तरं तत्र फिल्टर्स् इति अस्ति, एड फिल्टर्स् इति अस्ति। तदनन्तरम् अत्र अधः उपदेशः इति अस्ति। अत्र शोपदेशः अपि अस्ति, नोपदेशः अपि अस्ति। नोपदेशः इत्युक्ते मूलधातवः मूर्धन्यधातुः मूर्धन्यनकारः भवति इति अर्थः। अतः अत्र पश्यतु 35 धातवः सन्ति इति अस्ति। तदनन्तरम् अत्र नकारादयः धातुः अस्ति, मूलधातुः मूर्धन्यनकारादयः अस्ति। अतः एतेषु सर्वेषु धातुषु नत्वं भवति। किमपि संशयः अस्ति वा? अत्रापि भगिनी सारी सोपानम् अस्ति किल? Can you say that once in English? अत्र सोपानद्वयम् अस्ति। प्रथमसोपाने उपसर्गः योगः धातुः भवति, नकारादयः धातुः। वयं केवलं लट्लकाररूपं वयं सम्यक् जानीमः किल? अतः नयति, नमति एतत् सर्वं वयं जानीमः। अत्र तेषां धातुः अपि नकारादयः एव इति। अतः प्रायोगः नि इति धातुः, तस्य कृदन्तं रूपं नयनं, नि इति धातुः तस्य तिङन्तं रूपं नयति। अत्र नकारादयः अस्ति। नि धातुः नकारः प्रथमः वर्णः, अतः नकारादयः, दन्तव्य नकारादयः। किन्तु केवलं धातुः नकारादयः अस्ति चेत् न पर्याप्तं। तत्र मूलधातुः किं? मूलधातौ मूर्धन्यनकारादयः अस्ति वा इति अपि द्रष्टव्यं। तत्र मूलधातौ अपि नकारादयः अस्ति चेदेव नत्वं भवति। अतः प्रथमसोपाने दन्तव्यनकारः अस्ति वा, नकारादयः अस्ति वा धातौ इति द्रष्टव्यं। तदनन्तरं मूलधातौ मूर्धन्यनकारादयः अस्ति वा इति द्रष्टव्यम्। अवगच्छति वा? अत्र नि इति धातुः, केवलं धातुः, तत्र नकारः एव प्रथमः वर्णः। तदनन्तरं तस्य मूलधातुः किम् इति पश्यतु। नि इति मूलधातुः, तत्र मूर्धन्यनकारादयः अस्ति वा इति द्रष्टव्यम्। मूर्धन्यनकारः अस्ति मूलधातौ, अतः नत्वं भवति। स्पष्टं वा? एकं प्रश्नं। द्वितीय अतः धातुः मूलधातुः द्वयमपि द्रष्टव्यम्। धातौ दन्तव्यनकारः अस्ति वा प्रथमः वर्णः, मूलधातौ मूर्धन्यनकारः अस्ति वा प्रथमः वर्णः इति द्रष्टव्यम्। द्वितीयसोपाने मूर्धन्यनकारः नास्ति चेत् नत्वं न भवति। मूलधातुः अति मुख्यः विषयः। मूलधातौ अपि मूर्धन्यनकारः प्रथमः वर्णः अस्ति चेदेव नत्वं भवति। उदाहरणं दर्शयामि। अतः एतादृशं 35 नकारादिधातवः सन्ति। अतः एतेषु सर्वेषु अपि नत्वं निश्चयेन भवति। तत्र अहम् अष्टाध्यायी गत्वा
कथं द्रष्टव्यम् इत्यपि अस्ति स्लैड् मध्ये। अतः भवन्तः तत्रापि तादृशमपि, नो चेत् तत्रापि क्लिक् कुर्वन्ति चेत् तत्रापि गच्छति, नो चेत् सोपानं कथं तत्र भवति, अष्टाध्यायी गत्वा धातुपाठः, तदनन्तरम् आड् फिल्टर्स्, तदनन्तरं तत्र उपदेशः, तत्र शोपदेशः नोपदेशः इति भवति। नोपदेशः एव अस्माभिः नोदनं करणीयं, तदनन्तरं धातवः आवलिः आगच्छति। शोपदेशः इत्युक्ते नोपदेशः इत्युक्ते नकारादयः धातुः, मूलधातुः। शोपदेशः शोपदेशः प्रथमः। शोपदेशः इत्युक्ते शकारः प्रथमः वर्णः आगच्छति तत्र। धन्यवादः। किमपि संशयः अस्ति वा? एतावता स्पष्टं वा? अतः स्पष्टम्, अद्य स्पष्टम्। अस्तु। तत्र अष्टधातवः सन्ति। तत्र उपदेशे नकारादयः एव, मूर्धन्यनकारादयः नास्ति तत्र। पश्यतु तत्र किम् अस्ति, तत्र मूर्धन्यनकारः नास्ति, दन्तव्यनकारः एव अस्ति। अतः एतेषु धातुषु नत्वं न भवति। किमर्थं चेत् तत्र मूलधातुः मूर्धन्यनकारः नास्ति, अतः नत्वं न भवति। तत्र नर्द, तत्र उपसर्गः अस्ति, नर्दति इति तस्य लट्लकाररूपं, तत्र नत्वं न भवति, प्रनर्दति इत्येव भवति। तादृशं नृत्, तत्रापि तादृशमेव। परियोगः नृत् इति अस्ति चेत् परिनृत्यति इत्येव भवति, तत्र नत्वं न भवति। अतः अष्टधातवः सन्ति, एतेषु नत्वं न भवति। किमर्थं नत्वं न भवति? यद्यपि दन्तव्यनकारः अस्ति प्रथमवर्णः, किन्तु मूलधातौ किम् अस्ति, मूर्धन्यनकारः नास्ति, अतः नत्वं न भवति। अत्र समस्तपदे समासे कथं भवति इति केचनानि उदाहरणानि सन्ति। प्रयोगः नि वयं दृष्टवन्तः। अनन्तरं परि नि योगः नुल्, नुल् इत्यपि, ये सर्वे अपि कृत् प्रत्ययः, सर्वे अपि कृत् प्रत्ययः। यथा थवतु, थ, त्वा, तुमुन्, ये सर्वे कृत् प्रत्ययाः। तादृशं ल्युट्, नुल्, ल्यप्, थ, गै, ये सर्वे अपि कृत् प्रत्ययाः। लुट् इत्यस्य रूपं नयनं, नि लुट् रूपं किं, लुडन्तं रूपं किम् इत्युक्ते नयनं। तादृशं नि, तस्य नुल् रूपं नायकः। पच् इति धातुः अस्ति चेत् तस्य नुल् रूपं पाचकः इति भवति। तादृशम् अत्र नि इति धातुः, तस्य नुल् रूपं नायकः। तत्र प्र इति उपसर्गे निमित्तवर्णः अस्ति, परि इति उपसर्गे अपि निमित्तवर्णः अस्ति। ये सर्वे अपि नि नि एव धातुः अस्ति, नम् नः नम्, ये सर्वे धातौ अपि मूलधातुः प्रथमवर्णः मूर्धन्यनकारः एव, अतः नत्वं भवति। अतः परिनायकः। नि इत्यस्य लुडन्तं रूपं नयनं, प्रणयनं। नम् धातुः, तस्य लबन्तं रूपं नम्य, अतः प्रणम्य। नः इति धातुः, तस्य त रूपं नद्दः। गै, नम्, नामः इति भवति, परिणामः। तत्र सर्वत्र नत्वं भवति। संयुक्तपदे तादृशमेव, नम् धातुः एव स्वीकृतवती। प्र परि इति उपसर्गः एव भिन्नः। प्र इति उपसर्गे रेपः अस्ति, परि इति उपसर्गे अपि रेपः अस्ति, अतः निमित्तवर्णः अस्ति। धातुः, नम् धातुः, तस्य मूर्धन्य
मूलधातौ मूर्धन्य नकारः अस्ति प्रथमवर्णः, अतः नत्वं भवति, अतः प्रणमति परिणमति इति भवति। किमपि संशयः अस्ति वा? भगिनि स्वागतम्। अस्तु, धन्यवादः। अतः उपसर्गः धातुः एव मुख्यः विषयः। उपसर्गे निमित्तवर्णः भवति, धातौ नत्वं भवति। नत्वं कदा भवति? यदा धातौ प्रथमवर्णः नकारादयः अस्ति, मूलधातौ मूर्धन्य नकारादयः अस्ति, तदा एव नत्वं भवति। अत्र एकनिमिषम्। अतः अस्माभिः किं द्रष्टव्यम्? उपसर्गे निमित्तवर्णः रेपः अस्ति वा, धातुः नकारादयः वा, मूलधातुः मूर्धन्य नकारादयः वा, ये सर्वे अपि अस्ति चेत् नत्वं नित्यं भवति, नो चेत् नत्वं न भवति। उदाहरणं वयं दृष्टवन्तः, अतः पुनः तत्र नम् इति धातुः मूलधातुः नम, अतः नत्वं भवति। तादृशं नि धातुः, तस्य मूलधातुः नि, अतः नत्वं भवति। नत्वं न भवति कदा? धातौ प्रारम्भे प्रथमवर्णः नकारः नास्ति चेत्। उदाहरणं हन् इति धातुः अस्ति, अत्र नकारः प्रथमः वर्णः नास्ति, अतः नत्वं न भवति। उपसर्गे निमित्तवर्णः अस्ति, किन्तु धातौ प्रथमः वर्णः हकारः एव, न तु नकारः, अतः नत्वं न भवति। नृत् इति धातुः अस्ति, तस्य मूलधातुः नृति इति अस्ति, तत्र मूर्धन्य नकारः नास्ति, अतः नत्वं न भवति। परियोगः नृत्, अत्र लट्लकाररूपं प्रथमपुरुष बहुवचने नृत्यन्ति, तत्र नत्वं न भवति। अवगच्छन्ति वा? किमपि संशयः अस्ति वा? संशयः नास्ति। अस्तु, धन्यवादः। तत्र निषेधसूत्रम् अस्ति। वा निंस निक्ष निन्दाम्, अत्र त्रयः धातवः सन्ति, निसि निक्ष निधि इति। ये सर्वेषु धातुषु मूर्धन्य नकारः एव अस्ति मूलधातौ। निंस निक्ष एतत् धातुरूपं निंस निक्ष निन्दिति, मूलधातुः निसि निक्ष निधि इति। यद्यपि अत्र मूर्धन्य नकारः अस्ति मूलधातौ, तथापि नत्वं नित्यं न भवति, विकल्पेन भवति। रूपद्वयमस्ति, नत्वसहितरूपमपि अस्ति, नत्वरहितरूपमपि अस्ति, अतः नत्वं तत्र विकल्पेन भवति। केवलं त्रयः धातु, निक्ष निन्द निंस, येषु धातुषु नत्वं विकल्पेन भवति। अत्र समस्तपदे कथम् अस्ति? प्रनिंसनं प्रनिंसनम् इति अस्ति। संयुक्तपदे प्रनिंस्ते प्रनिंस्ते इति अस्ति। तादृशम्। अतः एतत् सूत्रं निषेधसूत्रम्। यद्यपि 35 धातवः वयं दृष्टवन्तः, तेषु धातुषु त्रयः धातवः अपि सन्ति, किन्तु अनेन सूत्रेण विकल्पेन नत्वं भवति। येषु धातुषु केवलं नत्वं विकल्पेन भवति, अन्येषु धातुषु न, एतेषु धातुषु एव।
अग्रे गच्छामः। अन्यत् निषेधसूत्रं नशेः शान्तस्य इति अस्ति। तत्र शकारान्तस्य नकारादेशो न भवति। यदा अत्र शकारः अस्ति, तस्मिन् स्थाने शकारः, तस्य स्थाने शकारः आगच्छति चेत् तस्मिन् समये अपि नत्वं न भवति। नश् धातुः नोपदेशः धातुः एव, तस्य मूलधातुः नश इति एव, किन्तु तदापि यदा अत्र शकारस्य स्थाने मूर्धन्ये शकारः आदेशः भवति तस्मिन् समये एव नत्वं न भवति। अत्र प्रयोगः नश् इति अस्ति। अत्र शकारस्य स्थाने मूर्धन्य शकारः आदेशः इति किमपि न भवति, अतः प्रणश्यति इति तत्र नत्वं भवति एव, लट्लकाररूपे भवति एव। किन्तु यदा ता इति प्रत्यय योजयित्वा अत्र पश्यामः चेत् शकारस्य स्थाने मूर्धन्य शकारः आदेशः भवति, अतः तत्र नत्वं न भवति। शकारः अस्ति चेत् नत्वं भवति, मूर्धन्य शकारः आदेशः भवति चेत् नत्वं न भवति, तावदेव। अत्रापि प्रा इति उपसर्गः अस्ति, उपसर्गे निमित्तवर्णः अस्ति, नश् इति धातुः, मूलधातुः अपि नश इति अस्ति, अतः नत्वं भवति। किन्तु यदा वयं ता इति कृत् प्रत्ययः योजयामः तस्मिन् समये शकारस्य स्थाने मूर्धन्य शकारः आदेशः भवति, तस्मिन् समये नत्वं न भवति। अतः एव नशेः शान्तस्य इत्युक्ते शकारस्य स्थाने मूर्धन्य शकारः आदेशः इति भवति चेत् नत्वं न भवति। तत्र सर्वेषु लकारेषु नत्वं भवति, केवलं लट्लकारे इति न, लङ्लकारे अपि भवति, ऋट् लोट् विधिलिङ् तत्रापि लट्लकाररूपं, सर्वे अपि लट्लकाररूपं, सर्वेषु लकारेषु नत्वं भवति। यदा उपसर्गे निमित्तवर्णः अस्ति, धातुः नकारादयः अस्ति, यदा मूर्धन्य नकारः मूलधातौ भवति तथा नत्वं भवति। अस्तु, इदानीं वयम् उपसर्गधातुः विषये दृष्टवन्तः। उपसर्गः कृत् प्रत्ययः विषये पश्यामः। अत्र किमर्थम् उपसर्गः धातुः इत्युक्ते नत्वं भवितव्यं चेत् विषयद्वयम् आवश्यकं, निमित्तवर्णः, दन्तव्यनकारः। अत्र उपसर्गे सर्वदा निमित्तवर्णः भवति एव, अतः तत्र किमपि चिन्ता मास्तु। किन्तु दन्तव्यनकारः कस्मिंश्चित् समये धातौ भवति, धातुः अपि वयं दृष्टवन्तः, केचन नियमाः सन्ति, तत् आश्रित्य एव, तत् अनुसृत्य एव भवति इति। केवलं 35 धातवः एव सन्ति, नकारादयः धातवः, मूर्धन्य नकारादयः धातवः, मूलधातुः इति। किन्तु धातवः 2000 अस्ति किल, अन्येषु धातुषु कथं नत्वं भवति? तत्र धातुः नकारादयः नास्ति, किन्तु प्रत्यये नकारः अस्ति चेत् तदापि नत्वं भवति। अत्र पश्यामः, उदाहरणं दृष्ट्वा किञ्चित् स्पष्टं भवति। अत्र उपसर्गः अस्ति प्र इति, ल्युट् प्रत्ययः, शानच् प्रत्ययः, अन्यर् प्रत्ययः, सर्वे अपि कृत् प्रत्ययः। अत्र उपसर्गात् निमित्तात् परस्य अचः उत्तरस्य कृतस्य नस्य नत्वं स्यात् इत्युक्ते अत्र कृत् प्रत्ययः, उपसर्गः अस्ति, धातुः या इति अस्ति, कृत् प्रत्ययः अन इति अस्ति। अत्र प्रत्यये नकारः अस्ति चेत् तस्मात् पूर्वं
किमपि अच्वर्णः अस्ति चेदेव नत्वं भवति। अतः सर्वेषु प्रत्ययेषु नकारात् पूर्वं अच्वर्णः न भवति। केषु प्रत्ययेषु एव भवति। तत्र लुट् प्रत्ययः, शानच् प्रत्ययः, अनियर् प्रत्ययः, तत्र सर्वत्र नकारात् पूर्वम् अच्वर्णः एव अस्ति। अत्र अकारः अस्ति लुट् प्रत्यये, शानच् प्रत्यये आकारः अस्ति, अनियर् प्रत्यये अकारः अस्ति, अतः नत्वं भवति। नकारात् पूर्वम् अच्वर्णः नास्ति चेत् आ इ ई उ ऊ ए ऐ ओ औ येषु किमपि वर्णः नकारात् पूर्वम् अस्ति चेदेव नत्वं भवति। अहं केवलं त्रयः प्रत्ययाः एव स्वीकृतवती। ये सर्वे अपि सम्यक् जानीमः इति कारणेन केवलं लुट् शानच् अनिय स्वीकृतवती। अन्येषु प्रत्ययाः अपि केचन सन्ति, तत्र नकारात् पूर्वम् इकारः आगच्छति, तदनन्तरं नकारात् पूर्वम् ईकारः अपि अस्ति इति चिन्तयामि। लुट् प्रत्ययः शानच् अनियर् वयं सर्वे सम्यक् जानीमः किल, अतः तदेव स्वीकृतवती। अतः उपसर्गे निमित्तवर्णः अस्ति वा इति द्रष्टव्यम्। कृत्यचः इति सूत्रे उपसर्गे निमित्तवर्णः अस्ति वा, कृत् प्रत्यये नकारः अस्ति वा, नकारात् पूर्वम् अच् वर्णः अस्ति वा इति द्रष्टव्यम्। तदा एव नत्वं भवति। पुनरेकवारं वदतु महोदय, कृपया। महोदय, एकः संशयः मम। इदानीं वयं किमर्थं कृत् प्रत्यय एतस्य सूत्रस्य आधारेण भवती उक्तवती, किन्तु मम अन्य पूर्वस्य सूत्रम् अट्कुट् वाङ् नुम् व्यवाये अपि तत् सूत्रस्य कारणेन अपि अत्र भवति एव न? आं महोदय, अत्र अट्कुट् वाङ् नुम् व्यवायेपि सूत्रं सर्वेषु सूत्रेषु भवति। रसाभ्यां लोणः अपि सर्वेषु सूत्रेषु भवति। तत् सूत्रम् आधारेण एव प्रयाणम् इति नकारस्य नत्वं भवति। एतत् सूत्रमपि न प्रयाणं न, तेन सूत्रेण न भवति। इत्युक्ते अट्कुट् वाङ् नुम् व्यवायेपि तदपि स्वीकरणीयं, तत् सूत्रमपि स्वीकरणीयम्। भवितुम् अर्हति महोदय, अहं चिन्तयामि। न, प्रयाणम् इति अखण्डपदं नास्ति खलु। ओके। अखण्डपदम् इत्युक्ते समानपदम्, एकमेव पदम्। किन्तु अत्र एकमेव पदं नास्ति, उपसर्गः इति एकं पदम् अस्ति, तदनन्तरं यानम् इति एकं पदम् अस्ति, तत् संयोजनं भवति, संयुक्तपदम् अस्ति। संयुक्तपदम् इत्युक्ते सकण्डपदे एव अस्ति। अस्तु महोदय, इदानीम् अवगतं, धन्यवादः। अतः तत्र उपसर्गे निमित्तवर्णः यतो समस्तपदमेव किल, सुबन्तमेव अस्ति। अत्र उपसर्गः अपि सुबन्तमेव, कृत् प्रत्ययः अपि सुबन्तमेव, अतः समस्तपदमेव। तत्र पूर्वपदे निमित्तवर्णः अस्ति वा, प्र इति पूर्वपदं, तत्र निमित्तवर्णः रेपः अस्ति। मध्ये अव्यवधायकवर्णः अस्ति, या इति अस्ति धातुः, तदपि अव्यवधायकवर्णः। तदनन्तरं कृत् प्रत्यये अत्र नियमः कः, नकारः अस्ति चेत् तस्मात् पूर्वम् अच् वर्णः अस्ति वा इति द्रष्टव्यम्। अत्र अकारः अस्ति, अकारः अच् वर्णः एव, अतः नत्वं भवति। अतः प्रयाणयोगः प्रयाण इति भवति।
प्रयाण इति नत्वं भवति, प्रयाणम् इति भवति। अतः ल्युट् प्रत्ययः योजयित्वा सर्वदा वयं प्रयाणं तत्पदं नपुंसकलिङ्गपदं यथा फलशब्दवत् तादृशमेव तस्य रूपाणि अपि भवति। प्रयाणं, प्रयाणे, प्रयाणानि तादृशमेव भवति। अतः सर्वदा ल्युट् प्रत्ययः इत्युक्ते नपुंसकलिङ्गपदं तस्य रूपाणि फलशब्दवत् भवति। प्रयाणम् इति रूपं, यथा फलं तादृशं प्रयाणम्। तदनन्तरं शानच् प्रत्ययः अस्ति, तत्रापि तादृशमेव उपसर्गः प्रा अस्ति, धातुः या, यम् इति आगमः तत्र मध्ये भवति। तदनन्तरम् आन एव शानच् प्रत्ययः, तत्र नकारात् पूर्वम् अच्वर्णः आकारः अस्ति, अतः नत्वं भवति। तत्र रूपं त्रयमस्ति, रूपाणि त्रीणि सन्ति। तत्र पर्यायमानः इति पुल्लिङ्गे भवति, पर्यायमाणा इति स्त्रीलिङ्गे, पर्यायमाणम् इति नपुंसकलिङ्गे भवति। रूपाणि अपि रामः शब्दवत्, लता शब्दवत्, फलं शब्दवत् भवति। तदनन्तरम् अनीयर्, तत्रापि तादृशमेव प्र इति उपसर्गः, निमित्तवर्णः अस्ति, मध्ये अव्यवधायकवर्णः। तदनन्तरम् अनीयर्, कृत्प्रत्ययः अनीयर् इति अस्ति, नकारात् पूर्वम् अच्वर्णः अकारः अस्ति, अतः प्रयाणीय इति प्रयाणीय इति भवति। तत्रापि रूपं पुल्लिङ्गरूपम् अस्ति, स्त्रीलिङ्गम् अस्ति, नपुंसकलिङ्गम् अस्ति, रामशब्दवत्, लता शब्दवत्, फलं शब्दवत् रूपाणि भवन्ति। अन्ये उदाहरणं परिमाण, प्रमाण, पर्याण तादृशं शानच् प्रत्यये प्रभायमान, परिभायमान इति अस्ति। तः पूर्वसूत्रे उपसर्गः योगः धातुः, किमर्थं धातोवेव नत्वं भवति। अत्र कृत्यचः इति सूत्रेण उपसर्गः योगः कृत्प्रत्ययः एव मुख्यं, कृत्प्रत्यये एव नत्वं भवति। नकारात् पूर्वम् अच्वर्णः अस्ति चेत् नत्वं भवति। किमपि संशयः अस्ति वा? अवगच्छन्ति वा? अवगच्छन्ति। आं महोदय, अवगतम्। अस्तु, धन्यवादः। तत्र निषेधसूत्रमपि अस्ति। अनियर् प्रत्यये मा इति अपि एकः धातुः, तत्र परिमाणीय इति भवति। अस्तु, गन्तव्यं आफीस् कार्याणि। अस्तु अस्तु महोदय, धन्यवादः। धन्यवादः। निषेधसूत्रं कृत्यचः इति सूत्रस्य निषेधसूत्रं न भापु पू कमि गमि प्यायि वेपाम्। तत्र 7 धातवः सन्ति। भा इति एकः धातुः, भू, पू, कमि, गमि, प्यायि, वेपाम् सर्वेषु नत्वं न भवति। येषु धातुषु नत्वं न भवति। कथं न भवति इत्युक्ते सूत्रमेव अस्ति। न बापु पु कमि गमि प्यायि वेपाम्। अतः एतेषु धातुषु यद्यपि अत्र उपसर्गे निमित्तवर्णः अस्ति, यद्यपि अत्र मध्ये अव्यवधायकवर्णः अस्ति, यद्यपि तत्र सर्वे नत्वस्य नियमाः सर्वे अपि सन्ति, तथापि नत्वं न भवति। किमर्थं चेत् सूत्र एव तत्र तादृशम् अस्ति, एतेषु धातुषु नत्वं न भवति इति। अतः प्रयोगः बा इत्यस्य लुडन्तं रूपं भानं योजयित्वा तत्र नत्वं न भवति। परिभाणं, ये सर्वे अपि कृत्प्रत्ययः एव, किन्तु
यद्यपि तत्र नकारात् पूर्वम् अच् वर्णः अस्ति चेदपि नत्वं न भवति एतेषु धातुषु। इत्येषां धातूनाम् उपसर्गस्तात् निमित्तात् उत्तरस्य कृत्स्थस्य नकारस्य नकारादेशो न भवति। इदं सूत्रं कृत्यचः इत्यस्य बाधकम्। अतः पूर्वे सूत्रे वयं किं दृष्टवन्तः, कृत् प्रत्यये भवति इति, किन्तु कृत् प्रत्यये येषु धातुषु न भवति। किमपि संशयः अस्ति वा? न न महोदय। अस्तु, तावदेव। वयं किञ्चित् अहम् एकं पदं वदामि, अखण्डपदं वा सकण्डपदं वा इति वक्तुं शक्नोति वा? प्रयत्नं करोति वा? प्रयत्नं करोमि। चक्राणां, तत्र एकमेव पदमस्ति वा, अखण्डपदं वा, नो चेत् समस्तपदं वा? चक्राणां एकमेव पदं महोदय। सम्यक् चक्रस्य षष्ठी विभक्ति बहुवचनं। सम्यक् भगिनि। अतः अखण्डम् एव। समुद्रेण अखण्डं वा सकण्डं वा? अखण्डमेव। समुद्र तस्य तृतीया विभक्ति एकवचनम्। अस्तु। करवस्त्राणि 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 समस्तपदम्। तत्र एव विषयः अस्ति। अस्तु। कर एकपदं, वस्त्राणि एकं पदम् एव, किन्तु निमित्तवर्णः कुत्र अस्ति? उत्तरपदे अस्ति वा पूर्वपदे अस्ति? वस्त्राणि अत्र रेफः अस्ति खलु? आम् आम् महोदय। अतः अखण्डपदं, समस्तपदं न, सकण्डं न। अत्र उत्तरपदे एव निमित्तवर्णः अपि भवति चेत् तत्र समानपदं एव भवति। अतः अखण्डं पदमेव करवस्त्राणि। प्रसारणं, सृ धातु अनयुट्। तत्र तु भवती अद्य पाठयति। उपसर्गः अस्ति चेदेव सकण्डपदम् इति न वक्तुं शक्नुमः। तत्रापि पदं पृथक् कुर्वन्तु। प्र इति एकं पदं, सारणम् इति एकं पदं, किन्तु सारणम् इति पदम् एव स्वीकुर्वन्तु। तत्र किम् अस्ति? निमित्तवर्णः अस्ति वा? अतः नत्वम् उत्तरपदे एव निमित्तवर्णः अपि अस्ति, तत्र एव नत्वस्य कार्यमपि भवति इत्युक्ते अखण्डपदम्। अस्तु अस्तु महोदय। अतः केवलम् उत्तरपदं स्वीकृत्य पश्यन्तु, तत्र निमित्तवर्णः अस्ति वा नास्ति वा इति। निमित्तवर्णः तत्र एव भवति चेत्, उत्तरपदे एव अस्ति चेत् तत्र सकण्डं नास्ति, अखण्डम् एव, समानपदम् इत्येव वक्तव्यम्। तदनन्तरं गिरिगुहाणां, अखण्डपदमेव। अखण्डं वा?
निमित्तवर्णः कुत्र अस्ति? गिरिगुहाणाम्। पूर्वपदे उत्तरपदे सकण्डं गिरि एकं पदं, गुहाणाम् इति एकं पदं। तत्र गुहाणां तत्र निमित्तवर्णः नास्ति, पूर्वपदे एव गिरि तत्र एव निमित्तवर्णः अस्ति, अतः सकण्डम्। केन सूत्रेण इति वक्तुं शक्नोति वा? गिरिगुहाणाम् पूर्वस्य गिरिगुहाणाम् अत्र विभक्तिरूपमेव अस्ति, नाम् इति षष्ठी बहुवचनम्। आम् विभक्तिरूपम् अस्ति चेत् किं सूत्रं भवति? भवती पूर्वस्मिन् कक्षायाम् एकं सूत्रं अत्र अस्ति महोदय। पूर्वपदात् प्रातिपदिकान्त न पूर्वपदात् संज्ञामगः किमपि नामकरणम् अस्ति चेदेव उत्तरायणं, रामायणं, दक्षिणायनं, शूर्पणखा, किन्तु अत्र विभक्तिरूपम् अस्ति, षष्ठी विभक्ति बहुवचनं गिरिगुहाणाम्। अत्र समस्तपदम् एव। गिरि निमित्तवर्णः पूर्वपदे अस्ति, उत्तरपदे गुहाणां तत्र नत्वस्य कार्यं भवति, गुहाणाम् इति षष्ठी बहुवचनम्, अतः प्रातिपदिकान्तनुं विभक्तिषु च इति सूत्रेण तत्र नत्वं भवति। अतः विभक्तिरूपम् अस्ति चेत् प्रातिपदिकान्तनुं विभक्तिषु च सूत्रम्। अस्तु महोदय, अहं पूर्वस्य कक्षायां न आगतवती तथा। अस्तु अस्तु भगिनि, चिन्ता मास्तु। आम् इदानीम् अवगतम्। श्रवणेन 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 श्रवणं श्रवणशब्दस्य किन्तु अत्र अपि श्रु धातु ल्युट् प्रत्ययः भवति श्रवण, किन्तु अखण्डपदम् एव महोदय। अखण्डपदम् एकमेव पदं, सत्यम्, एकमेव। तृतीया विभक्ति एकवचने अस्ति, श्रवणेन। अस्तु, प्रभूणाम् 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 तत्र अपि अखण्डपदमेव, प्रभु शब्दस्य षष्ठी विभक्ति बहुवचनं। सम्यक्, प्रभूणाम्। प्रातिपदिकविभक्तिषु न, तत्र प्रातिपदिकान्तविभक्तिषु न, अखण्डपदमेव, समस्तपदं नास्ति। अस्तु वा महोदय? आम्, एकमेव पदं महोदय। प्रभूणाम् इति प्रभुशब्दस्य षष्ठी बहुवचनम्, अतः प्रा इति अस्ति चेदेव वयं न वक्तुं शक्नुमः अत्र उपसर्गः एव अस्ति इति। अत्र प्रभुशब्दस्य षष्ठी बहुवचनम्, अतः प्रभूणां तत्र अखण्डपदम्, एकमेव पदमस्ति। अस्तु, किमपि संशयः अस्ति वा? किमपि संशयः अस्ति चेत् पृच्छन्तु। नत्वस्य विषये महोदय, कुमति च एतत् स्लैड् दृष्टवती अहं न। अत्र कुमति च इति सूत्रे उदाहरणार्थं प्रयोगेन इति स्वीकुर्मः। अत्र प्र इति उपसर्गः अस्ति, योगेन इति उत्तरपदम्। अत्र पूर्वपदे
निमित्तवर्णः अस्ति रेपः प्र इति योगेन मध्ये अपि अव्यवधायकवर्णाः एव सन्ति किन्तु तत्र गकारः अस्ति कवर्गीयवर्णः गकारः अस्ति अतः कुमति च इति सूत्रेण तत्र नत्वं नित्यं भवति न तु विकल्पेन अतः उत्तरपदे किमपि कावर्गीयवर्णः अस्ति चेत् तदा नत्वं विकल्पेन न भवति अत्र प्रातिपदिकान्त नुम् विभक्तिषु च इति सूत्रे विकल्पेन भवति नत्वम् अतः रूपद्वयं भवति किन्तु तदनन्तरं कुमति च इति सूत्रेण तत्र नत्वं नित्यं भवति यदा कावर्गीयवर्णः किमपि उत्तरपदे अस्ति चेत् अस्तु महोदय अन्य एक भवत्याः गृहकार्यं द्विवारम् आगच्छति द्विवारं वा आम् अहं द्विवारं दृष्टवती अहं न जानामि एकमेव गृहकार्यं सप्तदशदिनाङ्कं अहं पश्यामि भगिनि पश्यामि किमर्थं न जानामि अहं द्विवारं द्वयोः अपि अहं दृष्टवती एकमेव प्रश्नानि एकमेव किन्तु द्विवारम् आगच्छति अहं चिन्तयति किमर्थम् इति अस्तु अहं पश्यामि दृष्ट्वा एकं गृहपाठम् अहं डिलीट् करोमि धन्यवादः अस्तु भगिनि धन्यवादः सूचनार्थं धन्यवादः किमपि प्रश्नः अस्ति वा किमपि संशयः अस्ति वा विषये 11 सूत्राणि सन्ति अस्तु ओके या दृष्टवन्तः सूत्राणि सब रेफरेन्स् अस्ति ओके आम् अत्र आं महोदय ओके धन्यवादः धन्यवादः प्रार्थना श्लोकं वदामः वा उक्त्वा समापयामः वा नो प्रॉब्लम भगिनी वदति वा न महोदय अहं रात्रौ कक्षा न आगन्तुं शक्नोमि अन्य एका कक्षा अस्ति पूर्वम् आगतवती अनन्तरं न आगन्तुं शक्नोमि अस्तु प्रातः अस्ति अतः आगच्छामि अस्तु भगिनि अस्तु वदामि सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्री गुरुभ्यो नमः हरिः ॐ धन्यवादः धन्यवादः for your SB class you use a slide and all for the SB class you use the slides and all and Mahodaya. Okay. It is in the physical class or Zoom? Zoom session Mahodaya. SAFL iti Sanskrit as foreign language iti ekah कार्यक्रमः अस्ति. Okay. तत्र ऑनलाइन मध्ये एव कक्षा प्रचलति. Okay. अत्र स्लाइड मध्ये एव पाठयामि. Zoom मध्ये कोयम्बतूर मध्ये फिजिकल क्लासेस एव फिजिकल क्लास अपि अस्ति किन्तु this one is regarding the college admission high school credit program iti कार्यक्रमः. Okay. So it's a 3 years program. When the students finish this, so this is meant for only 8th grade through 12th grade. Okay. So they participate in this program and they get some credits
they can Okay. show Sanskrit as a world language in the college admission. Okay. Okay. Here, Where are Dakshina you? Bharatyaha only physical classes, not through Zoom. That's the Which problem. one? Dakshina one? Bharati, Samskrit Bharati, Dakshina Bharati Shaka, they conduct only through physical, not through Yeah, in Zoom. Sanskrita Bharati, we have only the SAFL program, as this is used in college admission. It is Okay. conducted as an online class. Okay. But in the weekends, they conduct class here on every Saturday morning. We have in Fremont Kendram. Okay. There are so many Kendrams here, so many locations here. But everywhere the classes are in person only. Adult classes also in person, and Balavarga, that also in person only. Only the SAFL program they conducted online. Okay. Okay. Only this program. Going to For physical rest of classes is very difficult. No? Yeah, it is difficult. It is difficult. If I had to go to the Bharatiya Vidya Bhavan in Coimbatore, I have to travel 18 kilometers. Oh. So it's very difficult. So it's very close. Only during COVID they conducted little bit 2 months, 3 months physical classes, but that was not up to the mark, of course. But the teachers, you can join Uttara Tamil Nadu. Some Zoom classes are going on for online. Okay, that is not necessary, but I joined the Jayakumar's classes. This is the Harsha Bhaiva Kendra classes I am attending. I am just telling information. Okay. Thank you, madam. And Vyoma classes are also online only. Yeah. Okay. She has been taking classes long before, like 10 years back, 11 years back. She has been taking classes, and her classes are super. Not only her, so many classes in Vyoma by Ram Subramanian sir and others. So many others. There are many teachers there in Vyoma. Kalidasa Shloka, Abhignana Shakuntalam, Kavyam, all those things. They have Tamil class also. Explanation in Tamil is also given. Yeah. So many teachers, so many very expert teachers are there in Vyoma. Yeah. Visalakshmi madam also teaches. Yeah. நான் அவளோட தான் பார்த்தேன் ஒரு கிளாஸ் விசாலாட்சி ரொம்ப நல்லா எடுத்திருந்தா. For our MA, I'm taking reference from Visalakshmi madam's class. நம்ம போன கிளாஸ்லயே சூத்திரம்ல இது உதாரணம்லாம் பார்த்தோம்னா நிறைய வந்து காளிதாச காவியம்ல இருந்து தான். அபிஞான சாகுந்தலம், அப்புறம் மேகதூதம், ஆமா, அப்புறம் ஒண்ணு வந்து ஐ திங்க் பத்ம புராணம் நினைக்கிறேன், அதுல இருந்து ஒண்ணு இருந்தது. பட் நிறைய இந்த நத்வ நிஜந்தம் புக்ல வந்து இந்த புக்ல பார்த்தேன்னா ஜனார்தன ஹெக்டே அதுவும் இந்த பர்டிகுலர்லி நத்துவம் விஷயத்துல அவர் கொடுத்திருக்கிற அந்த சமாச பதம் எல்லாமே வந்து காளிதாசரோட காவியத்துல இருந்து தான் கொடுத்திருக்காரு நிறைய வார்த்தைகள் வந்து. Because you're talking about Samskrita Bharati's book, Natvam. ஆமா, ஏன்னா இந்த புக்ல என்ன ரூல்ஸ் இருந்ததோ நான் அதை மட்டும் தான் இப்ப எடுத்தேன். No problem. இன்னும் நிறைய ரூல்ஸ் இருக்கு, 39 ரூல்ஸ் இருக்கு நத்துவத்துக்கு. முக்கியமான ரூல்ஸ் இவர் என்ன கொடுத்திருக்காரோ இந்த புக்ல அதை மட்டும் தான் நான் எடுத்தேன். நம்ம காமனா இததான் யூஸ் பண்ணுவோம், அதனால. Thank you. Dhanyawad. Dhanyawad.